श्रीपूर्णबोधगुरुतीर्थपयोब्दि पारा कामारिमाक्षविषमाक्षशिरः स्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेश सत्त्वा नीचोच्छ समेत दुर्वाद्यजापति गिलै गुरुराघवेन्द्र वाग्देवता सरिधमुं विमलीकरोतु श्रीराघवेन्द्रः सकलप्रदाता प्रदाता स्वपाद कञ्जद्वय भक्तिमध्यः अघाद्रिसम्भेदन दृष्टिवज्रह। क्षमा सुरेन्द्रोऽवतु मां सदायम् श्रीराघवेन्द्रो हरिपादकञ्जनिषेवणालब्धसमस्तसम्पत् देवस्वभावो दिविजद्रुमोय मे सततं स भूयात् भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रहनिग्रहेशो दुरत्ययोपप्लवसिन्धुसेतुः निरस्तदोषो निरवध्यवेषः प्रत्यर्थिमूकत्वनिधानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैकरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिर्विज्ञानवाग्देहसुपाटवादीन् दत्वा शरीरोत्त समस्त दोषान् हत्वा स नो व्याद्गुरुराघवेन्द्रः यत्पादोदक सुरनदी मुख्यापगासाधिता। साधिता सङ्ख्यानुत्तम पुण्यसङ्घविलसत् प्रख्यात पुण्यावह दुस्तापत्रय नाशनो भुवि महावन्ध्या सुपुत्रप्रदो ग्रहमहापापहस्त्रंशये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायिता मानसाये यत्पादपद्म स्तद्धर्शनम् दुरितकानन सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमध्वमतवर्धनः विजयीन्द्र कराब् ज्योत्था सुधीन्द्र वरपुत्रकः श्रीराघवेन्द्रो यतिराट् गुरुर्मे स्याद्वयापहः ज्ञानभक्तिसुपुत्रायुर्यशः श्रीपुण्यरर्धनः प्रतिवादी जयस्वान्ता भेद गुरुः सर्वविद्या प्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो अपेक्षित प्रदातान्यो राघवेन्द्रान्न विद्यते दया दाक्षिण्य वैराग्य वाक्पाटव मुखाङ्कितः शापानुग्रह शक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञाना संशयापस्मृतिक्षयः पन्द्रा कम्पवचः कौण्ठ्यामुखा ये चेन्द्रियोद्भवः दोषास्ते नाशमायान्ति राघवेन्द्र श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः मन्त्रतः जपिताद्भाविता नित्यम् मिष्टार्तास्युर्नातु संशयः हन्तु न कायजान् दोषा नात्मात्मीय सर्वानपि पुमर्थांशु ददातु गुरुरात्मवे इति कालत्रये नित्यम् प्रार्थनाम् यः करोति सः मुत्राप्त सर्वेष्टो मोदते नात्र संशयः अगम्य महिमा लोके राघवेन्द्रो महायशः श्रीमध्वमत दुग्धा बिधिचन्द्रोऽवतु सदा सर्वयात्रा फलावाप्त्यै यथाशक्ति प्रदक्षिणम् करोमि तव सिद्धस्य वृन्दावन गतञ्जलम् शिरसा धारयाम्यध्या सर्वतीर्थः फलाप्तये सर्वाभीष्टार्थ नमस्कारम् करोम्यहम् तव सङ्कीर्तनम् संसारे क्षयसागरे प्रकृतितो गाधे सधा दुस्तरे सर्वावध्य जलग्रहैरनुपमै कामादि भङ्गाकुले नानाविभ्रदुर्भ्रमेमित भयस्तोमादि घेनोत्कटी दुःखोत्तृष्ट विशेषमुद्धरा गुरो मामग्नरूपम् सदा फलश्रुति राघवेन्द्र गुरुस्तोत्रम् यः पठेद् भक्तिपूर्वकं तस्य कुष्ठादि रोगाणाम् निवृत्तिस्वरया भवेत् अन्धोऽपि दिव्य स्याद्धेडमूकोऽपि वाक्पतिः पूर्णायुः पूर्णसम्पत्तिः स्तोत्रस्यास्य जपाद्भवेत् यः पिब्बे जलमेतेन स्तोत्रेणैवाभिमन्त्रितम् तस्य कुक्षिगताः दोषाः सर्वे नश्यन्ति तत्क्षणात् यद्वृन्दावनमासाद्य पङ्गुः खञ्जोऽपि वा जनः स्त्रोन हुरिया दक्षिण नमस्ती स देव गुरुराज प्रसाद सोम सूर्योपरागे छा समागमे योनुत्तम विदम विद्स्त्र अष्टोतर शतम जपे भूत प्रेत पिशाचादी पीड़ा न जायते एतत् स्तोत्रं समुच्चार्य गुरुवृन्दावनान्तिके दीपसंयोजनाज्ञानम् पुत्रलाभो भवेद् ध्रुवम् परवादीजयो दिव्यज्ञानभक्त्यादिवर्धनम् सर्वाभीष्ट प्रवृद्धि स्यान् कार्यविचारणा राजचोरा महाव्याघ्रा सर्प न जायते स्या स्तोत्रस्य प्रभावान्नात्र संशयः यो भक्त्या गुरुराघवेन्द्रचरणद्वन्द्वम् स्वरन्यः पठेत् स्तोत्रदिव्यमिदम् सदा न हि भवेत्तस्या सुखम् किञ्चन किन्त्विष्टार्थसमृद्धिरेव कमलानाथप्रसादोदयात् कीर्ति विभूतिरतुला साक्षी हयास्योत्र हि इति श्रीराघवेन्द्राय गुरुराजप्रसादतः कृतं स्तोत्रमिदं पुण्यं श्रीमद्भिर्यप्पण्णाभिधय्यः पूज्याय राघवेन्द्राय सत्यधर्मरताय च भजथाङ्कल्पवृक्षाय कामधेनवे इति श्रीराघवेन्द्रस्तोत्रम् सम्पूर्णम् श्रीकृष्णार्पणमस्तु